ओम नमो नारायण। हर हर महादेव। आए श्रीमद् भगवद गीता में आप सबका स्वागत, अभिनंदन, अभिवादन है। श्रीमद् भगवद गीता के प्रथम अध्याय के पारायण में भगवान श्री कृष्ण का मंगलाचरण करते हुए जो सगुण और निर्गुण दोनों ही प्रकार में हम सबके मध्य में प्रकट हैं, इस प्रकार से मंगलाचरण करते हुए हम प्रथम अध्याय के स्वाध्याय का पारायण करेंगे। ओम नमो नारायण। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगविरध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुन्वन्ति दिव्यैः स्तवैः वेदैः साङ्गपत्क्रमोपनिषदैः गायन्ति यमसामगाः ध्यानावस्थिततद्गतेन मनसा पश्यन्ति यमयोगिनः यस्यान्ति नासुरासुरगणः देवाय तस्मै नमः। देवाय तस्मै नमः। देवाय तस्मै नमः। श्रीमद् भगवद गीता प्रथमो अध्याय। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुत्सवः मामकाः पाण्डवाश्चैव किं कुर्वत संजय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यम् उपसंगम्य राजा वचनम् अब्रवीत् पश्येतां पाण्डुपुत्राणाम् आचार्यं महतीं च मूम व्यूढां द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शूरा महेश्वासा भीमा अर्जुन समायुधि युधानो विराटश्च द्रुपदस्य महारथः दृष्टकेतुश्च चेकितानः
काशीराजस्य वीर्यवान् पुरजित् कुन्तिभोजश्च शैवस्य नरपुङ्गवः युधामन्युश्च विक्रान्त उत्तिमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथः अस्माकं तु विशिष्टाये तान् निबोध द्विजोत्तमां नायका मम सैन्यस्य संज्ञार्थं तान् ब्रवीमि ते भवान् भीमश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामा विकर्णश्च सोमदत्तिश्च तथैव च अन्ये च बहवः शूरः मदर्थे त्यक्तजीवितः नानाशस्त्रप्रहरणः सर्वे युद्धविशारदः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विदम् एतेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थितः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य संजनयन् हर्षं कुरु वृद्धः पितामहः सिंहनाद्यं विनद्योच्चैः शङ्खं दद्मौ प्रतापवान् ततः शङ्काश्वभैर्यश्च पडवानक गौमुखः सहसेवाभ्यहन्यन्तः सशब्दस्तुमिलोऽभवत् तथा श्वेतैर्हैर्युक्ते महति स्यन्दने स्थितौ माधवः पाण्डवाश्चैव दिव्यो शङ्खौ प्रदद्मतु पाञ्चजन्यं हृषीकेशो देवदत्त्यं धनञ्जयः पौण्ड्रं दद्मौ महाशङ्खं भीमकर्मा वृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः धृष्टद्युम्नो विराटश्च सात्यकिश्च पराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहुः शङ्खा दद्मो पृथक् पृथक् साघोषो धार्तराष्ट्राणां हृदयानि व्यदारयत् नभश्च पृथिवीं चैव तुमुलो व्यनुनादयान् अथ भवस्थान् तान् दृष्ट्वान् धार्तराष्ट्रान् कपिध्वजः प्रवृत्ते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यमिदमाह महीपते अर्जुनवाच सेनयोरुभयोर्मध्ये रथं स्थाप्य मेचयुत यावदेतान् निरीक्षेऽहं योद्धकामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानान् वीक्षेऽहं यायेतेऽत्र समागतः धार्तराष्ट्रस्य दुर्बुद्धिर्युद्धे प्रियचिकीर्षवः संजय उवाच एवमुक्तो हृषीकेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमः सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुक्तः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्येतान् समवेतान् कुरूनिति तत्रापश्यतिस्ततान् पार्थः पितॄन् पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखीन् तथा श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि
तान् समीक्ष स कौन्तेयः सर्वान् बन्धूनवस्थितान् कृपया पर्याविष्टो विषीदन् इदम् अब्रवीत् दृष्टेमं सजनं कृष्णं ययुस्सुं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति बेपुतस्य शरीरे मे रोमहर्षस्य जायते गाण्डीवं संसृते हस्तात् त्वक्षे परिदाहते न च शक्नोम्य अवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोऽनुपश्यामि हत्वा स्वजन्माहवे न काञ्चे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषाम् अर्थे काञ्चितं नो राज्यं भोगः सुखानि च त इमेव स्थिता युद्धे प्राणांस् त्यक्त्वा धनानि च आचार्यः पितरः पुत्रास् तथैव च पितामहः मातुलः श्वशुरः पौत्रः श्याला सम्बन्धनिस्तथा एतान् हन्तुमिच्छामि घ्नतोऽपि मधुसूदन अपि त्रैलोक्यराजस्य हेतो किं नो मही कृते निहत्य धार्तराष्ट्रान् का प्रीतिः स्वजनार्दन पापमेवाश्रयेदस्मान् हत्वेतान् ततायिनः तस्मान्नार्ह वयं हन्तुं धार्तराष्ट्रान् स्वबन्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधवः यद्यप्येतेन पश्यन्ति लोभोपहत चेतसः कुलक्षये कृतं दोषं मित्रद्रोहे च पातकं कथं नागेयमस्माभिः पापादस्मान् निवर्तुतं कुलक्षये कृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्मः सनातनः धर्मे नष्टे कुलं कृष्णम् अधर्मोऽभिभवत्युत अधर्माभिभवात् कृष्णः प्रदर्शयन्ति कुलस्त्रियः स्त्रीषु दुष्टासु वार्ष्णेय जायते वर्णशङ्करः शङ्करो नरकायेव कुलज्ञानां कुलस्य च पतन्ति पितरो हेषां लुप्तपिण्डोदकक्रियः दोषैरेतैः कुलज्ञानां वर्णशङ्करकारकैः उत्साद्यन्ते जातिधर्मः कुलधर्माश्च शाश्वतः उत्सन्न कुलधर्माणां मनुष्याणां जनार्दन नरके नियतं वासो भवत्येते अनुशुश्रूषुः अहो वत् महत् पापं कर्तुं व्यवसिता वयं यद् राजसुखलोभेन हन्तुं स्वजनम् उद्यतः यदि माम प्रतीकारमशस्त्रं शस्त्रपाणयः धार्तराष्ट्रारणे हन्युस्तन्मे क्षेमतरं भवेत् संजय उवाच एवमुक्तार्जुनः सङ्ख्ये रतोपस्तुपाविशत् विसृज्य संशरं चापं शोकसंविघ्नमानसः। ॐ श्री इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः। अथ द्वितीयोऽध्यायः। संजय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णाकुलेक्षणं विषीदन्तमिदं वाक्यमुवाच मधुसूदनः। श्री भगवान उवाच। ये द्वितीय अध्याय प्रारंभ हुआ जिसमें भगवान श्री कृष्ण अर्जुन के विषाद का उत्तर देना प्रारंभ करेंगे। यहाँ से भगवान कृष्ण श्री भगवान उवाच
कुतस्त्वाकश्मलमिदं विस्मे समुपस्थितम् अनार्यजुष्टम् असर्गं कीर्तिकरम् अर्जुन क्लैब्यं मा स्मागमः पार्थनेतत्युपपद्यते क्षुद्रं हृदय द्रौवल्यं त्यक्तोत्तिष्ठ परं तप। अर्जुन उवाच कथं भीष्मम् अहं सङ्ख्ये द्रोणं च मधुसूदनः इषुभिः प्रतियत्स्यामि पूजाहारवरिसूदनः गुरून् हत्वा निमहानुभावान् श्रेयो भोक्तुं भैक्षमपीह लोके हत्वार्थकामास्तु गुरून्